डॉक्टर प्रोफेसर माधवन महोदयं परिचारयितुम् अवसरमेव मम प्राप्तः इत्यतः धन्योऽस्मि इति अहं भावयामि। अस्य महोदयस्य मातामहः माणिमाधवचाक्यर् महोदयः पद्मश्री प्राप्तवान् अस्ति, यश्च रसाभिनयचक्रवर्ती इति विश्वविख्यातो वर्तते। एतस्य महोदयस्य प्रयत्नेनैव केरलीयमन्दिरेषु दृश्यमानाः चाक्यार् कूडियाट्टं चेति नाट्यप्रयोगाः केरलात् बहिरागताः प्रदर्शिताश्च चेन्नै मुम्बै इत्यादिषु नगरान्तरेषु। महोदयः संस्कृतपण्डितोऽपि आसीत्। माधवन् महोदयस्य मातापितरौ तङ्गमुपाणिवादः दामोदरपाणिवादाश्च द्वावपि संस्कृतज्ञौ। एतान् त्रीनपि विद्यागुरवः इति परिगणयति माधवन् महोदयः। माधवन् महोदयस्य संस्कृतसाहित्यशास्त्राध्ययनं किल्लिकुरुस्सि मङ्गलं संस्कृतशालायां श्रेष्ठपण्डितानां समीपे पारम्परिकपद्धत्या प्राचलत्। पूर्वोक्त नाटकप्रयोगेष्वपि महोदयस्य प्रवेशः जातः दृश्यते, यतोहि महोदयस्य परिवारः देवालयेषु प्रवर्तमानेषु उत्सवादि कार्यक्रमेषु प्रतिवर्षं नियुक्तो भवति स्म। अग्रे महोदयः MA परीक्षायां प्रथमस्थानं स्वर्णपदकं च प्राप्तवान्। पार्वतीस्वयंवरस्य सम्पादनं समीक्षणं च इति विषयमधिकृत्य स्ववादनमण्डलेन विद्यावारिधिः तन्नाम PhD उपाधिमपि प्राप्तवान्। केरलीयदेवालयकलाविशेषेपि एषः महोदयः कृतभूरिपरिश्रमोऽस्ति। केरलस्य पालक्काड् नगरे विद्यमाने सर्वकारीयमहाविद्यालये महोदयः 30 वर्षाणि पाठितवान्। तत्र महोदयः प्राध्यापकः संस्कृतविभागप्रमुखश्च आसीत्। कालिकट् नगरे विद्यमानस्य सर्वकारीयमहाविद्यालयस्य प्राचार्यः सन् कार्यं कृतं वर्तते महोदयेन। केरलस्य विश्वसंस्कृतप्रतिष्ठानम् इत्यस्य निर्मातृषु अन्यतमो वर्तते डाक्टर् माधवन् वर्यः। तस्य उपाध्यक्षो भूत्वा कार्यमपि अकरोत्। इदमेव अग्रे तत्रत्यः संस्कृतभारती अभवत्। महोदयः विद्याभारती संस्थायाः राष्ट्रीयाध्यक्षस्थानमपि अलङ्कृतवान्। इदानीमपि दक्षिणभारतविभागस्य अध्यक्षो वर्तते। इत्थं महोदयः संस्कृतविषये कृतभूरिपरिश्रमः अस्ति। तस्य केचन प्रकाशकाः एवं वर्तते। पार्वतीस्वयंवरं चम्पूकाव्यं, प्रार्थना इति मलयाळभाषायाम्, एवमेव आदिशङ्करभगवत्पादानां विष्णुभुजङ्गप्रयातं तथा मातृपञ्चकं विषयमधिकृत्य मलयाळभाषायां पुस्तकं लिखितं वर्तते। तत्र जरासन्धवधां दिग्विजयम् इति चम्पूकाव्यस्य सम्पादकोऽपि वर्तते महान् महोदयः। इत्थं महोदयः पण्डितः, शिक्षणतज्ञः, शास्त्रकोविदः, देवालयकलाविषयेषु तज्ञः, वाग्मी सन् अस्माकं पुरतः अद्य वर्तते इति अस्माकं भाग्यः। डाक्टर् माधवन् महोदयः अस्मान् उद्बोधयतु इति प्रार्थयामि। अस्मिन् उपन्यासस्य दाता अस्ति श्रीमान् सुजित कुमार महोदयः। सूर्यस्पर्धिगिरीणम् ऊर्ध्वतिलकप्रोद्भासिफालान्तरिं कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासावृतम्
രണ്ടോദ്യന്മഖരാഭകുണ്ടലയുഗം കണ്ഠോജ്വലൽ കൗസ്തുഭം ത്വദ്രൂപം വനമാല്യഹാരപടല ശ്രീവത്സദീപ്രം ഭജേ കേയൂരാംഗത കങ്കണോത്തമ മഹാരത്നാംഗുലീയാംഗത ശ്രീമദ്ബാഹുചതുഷ്ക സംഗത മഹാശംഖാരിപങ്കേരുഹം കാഞ്ചന കാഞ്ചിലാഞ്ചിതരസൽ പീതാംബരാലംബിനീം ആലംബേ വിമലംബുജദ്യുതിപദം മൂർത്തിം തവാർത്തിച്ഛിദം നൂതന ജലധരരുചയേ ഗോപവധൂടീതുകൂലചൗരായ തസ്മൈ കൃഷ്ണായ നമഃ സംസാരമഹീരുഹസ്യ ബീജായ ശ്രീ ഗുരുഭ്യോ നമഃ. ഉപസ്ഥിതാः വേർവാണ വൈഭവസ്യ വിദ്യാഭാരത്യാः തഥാ ശൈക്ഷണിക സമിത്യാശ്ച സമാദരണീയാः പദാധികാരിണः സംസ്കൃത ഉപാസകാः ഭ്രാതരഭഗിന്യः महदिदं प्रमोदस्थानं यदस्मिन् महानगरे एकस्मिन् शान्ते सभागृहे संस्कृतोपासकैः सह अस्मिन् कालांशे उपवेष्टुं संस्कृतसम्बद्धानां विषयाणां चर्चां कर्तुं च वयं देव्याः सरस्वत्याः अनुग्रहेण प्राप्तावसराः इति. अयं संसारः विचित्र इति मन्यन्ते आचार्याः. अयं संसारः असारः इति मन्यन्ते विद्वांसः. असारे संसारे संसारोऽयम् अतीव विचित्रः इत्याद्युक्तयः प्रसिद्धाः. मया आरम्भे मङ्गलश्लोकरूपेण पाठिते संसारमहीरुहस्य बीजाय इत्यस्मिन् भागेऽपि अस्य संसारस्य वृक्षरूपेण कल्पना कृता दृश्यते. संसारमहीरुहस्य बीजाय तस्मै कृष्णाय नमः इत्युक्ते श्रीकृष्णाख्याय परमात्मनि श्रीकृष्ण परमात्मनि नमः. तत्र विशेषणरूपेण उक्तं संसारमहीरुहस्य बीजाय. संसार एव महीरुह वृक्षः तस्य बीजाय. एवं संसारः एकः महीरुह भवति वृक्षः भवति इति कल्पना प्राचीनैः आचार्यैः कृता दृश्यते. पुनश्च संसारविषवृक्षस्य इति सुभाषिते श्रूयते. संसारः न केवलं वृक्षः अपि तु विषवृक्षः. एवं तर्हि विषवृक्षस्य फलं कीदृशं भवति इति चिन्ता करोति. विषवृक्षस्य विषमयस्य वृक्षस्य फलमपि विषमयं भविष्यति. परन्तु आचार्याः वदन्ति अस्य संसाराख्यस्य वृक्षस्य विचित्रं फलद्वयम् अस्ति. कीदृशं फलद्वयं तदेव उच्यते. द्वे फले अमृतोपमे.
अस्य संसाराख्यस्य विषवृक्षस्य द्वे फले स्तः फलद्वयं तु कीदृशम् अमृतोपमम् विषमयस्य वृक्षस्य फलं विषमयमेव स्वाभाविकरीत्या भवितुम् अर्हति परन्तु अस्य संसाराख्यस्य वृक्षस्य फलद्वयम् अपि अमृतोपमम् के द्वे फले इति चिन्तयामः तत्रैव काव्यामृतरसास्वाद संगति सज्जनैः सह फलद्वयमेव प्रथमं काव्यामृतरसास्वादः काव्यरूपस्य अमृतस्य आस्वादनमेव एकं फलम् अपरं तु संगति सज्जनैः सह सज्जन संसर्गः एवं फलद्वयमस्ति काव्यामृतरसास्वादः सज्जन संसर्गश्च महदिदं प्रमोदस्थानं यदस्मिन् दिने अस्मिन् अवसरे अस्मिन् कालांशे द्वयम् अपि एकत्र मिलितम् काव्यामृतचिन्तनं भवति तेन सह बहूनां संस्कृतोपासकानां भवादृशानां सान्निध्येन सम्पर्केण च वयं धन्याः भवामः तस्मात् सर्वेषां संस्कृतोपासकानां कृते महदिदं प्रमोदस्थानम् इत्युच्यते तत्र काव्यम् इत्युक्ते काव्यं नाम किं कवे कर्म काव्यम् इति सामान्यरीत्या वक्तुं शक्यते कवेः वाणी काव्यरूपतया परिणमति कविरेव प्रथमः तेन काव्यरचना क्रियते आदिकविना वाल्मीकिना तदेव सूचितम् अस्ति कस्मिन्नपि अपूर्वे अवसरे मया किञ्चित् उक्तं किमुक्तं किमिदं व्याहृतं मया इति आदिकवि स्वयमेव पृच्छति मया किमुक्तं यदृच्छया किमपि मया उक्तमासीत् काव्यवाणी आगता आसीत् किमुक्तं स्मरति स्मारयति च वस्तुतः तत्र किं जातं कवेः हृदि करुणा आगता स्वतः कवि करुणार्द्रचित्तः करुणार्द्रचित्तस्य तस्य हृदये पुनः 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 करुणा आगता भाजने यदस्ति ततोप्यधिकं भाजनं यद् गृहीतुं समर्थं ततोप्यधिकं जलं तत्र समर्प्यते चेत् किं भवति बहिरागच्छति एवं कवि हृदयं यदा करुणारसपूर्णम् अभवत् तदा बहिः निस्सरति स्म शोकः श्लोकरूपेण बहिरागतः काव्यस्य आत्मा स एव अर्थः तथा च आदिकवे पुरा यत् क्रौञ्च दर्शनात् प्राप्तं शोकश्लोकत्वमाह शोकः एव श्लोकतया परिणतः एवं हृदये यत् परिपूर्णं भवति तदेव बहिरागच्छति कविभिः साक्षात्कृतानां विकार विचाराणाम् आविष्करणं तैः एव सुन्दरतरैः पदैः क्रियते अत एव दृष्टपूर्वाः अपि अर्थाः अस्माभिः नूतनतया काव्येषु दृश्यते परिशील्यते तादृशे काव्ये
यदा चित्ताकृता काव्यं नाम किम् तस्य कति भेदाः सन्ति के विषयाः तदन्तर्गताः सन्ति तत्र मुख्यः अंशः कः गुणाः के अलङ्काराः के इत्यादि विषये यदा चिन्ता जाता तदा अलङ्कारशास्त्रं जातं तत्रत्याः आचार्याः काव्यविभागं कृतवन्तः प्रथमतया एवम् उक्तं काव्यं द्विधा विभक्तं दृश्यं श्रव्यं च यद् द्रष्टुं शक्यम् अभिनेतुं शक्यं यस्य रूपम् अस्ति तस्य काव्यस्य दृश्यकाव्यम् इति तदभिनीयते चतुर्विधैः अभिनयैः तस्य रङ्गे प्रयोगः भवति तादृशं भवति दृश्यकाव्यं यस्य पुनः काव्यस्य रङ्गे प्रयोगः नास्ति केवलं पठित्वा श्रुत्वा च यत् काव्यम् आस्वाद्यते तस्य काव्यस्य श्रव्यम् इति श्रव्यं तत् काव्यमाहु यन्नेक्ष्यते नाभिनीयते इत्याचार्यः यद्दृश्यते तद्दृश्यकाव्यं तत्र रूपारोपोऽस्ति तस्मात् तस्य रूपकम् इति संज्ञा अस्ति दशरूपकाणि सन्ति उपरूपकाणि सन्ति तेषां विस्तरः नाट्यशास्त्रे नाट्यशास्त्रसम्बद्धेषु इतरेषु ग्रन्थेषु च वर्तते दृश्यविभागः तत्र अस्ति वयं श्रव्यकाव्यम् अधिकृत्य चिन्तयामः श्रव्यं काव्यं यत् श्रुत्वा पठित्वा आस्वाद्यते तादृशं श्रव्यं काव्यं त्रिधा विभक्तं गद्यं पद्यं मिश्रं च यद् गद्यमयं वर्तते तद् गद्यकाव्यम् इत्युच्यते यत् पुनः पद्यमयं वर्तते तस्य पद्यकाव्यम् इति महाकाव्यानि खण्डकाव्यानि बालकाव्यानि शास्त्रकाव्यानि स्तोत्रकाव्यानि सर्वं तदन्तर्गतं भवति एवं पद्यमयानां काव्यानां बाहुल्यमस्ति संस्कृतसाहित्ये गद्यकाव्यापेक्षया एतद्द्वयम् अपि अतिप्राचीनकाले एव प्रसिद्धं वर्तते अत एव प्राचीनैरालङ्कारिकैः काव्यद्वयमेव मुख्यतया निर्मितं विवृतं कालान्तरे मिश्रम् अपि अस्ति इत्युक्तम् आचार्यदण्डिना उक्तं गद्यपद्यमयी काचित् चम्पूरित्यभिधीयते गद्यपद्यमयी काचित् रचना अस्ति तस्याः संज्ञा चम्पू चम्पू इति उकारान्त स्त्रीलिङ्गोऽयं शब्दः चपि धातोः निष्पन्नः चम्पयति चमत्करोति चमत्कृत्य पुनाति इत्यर्थे चम्पू शब्दः चम्पू नामक मिश्रं काव्यं मिश्रम् इत्युक्ते केवलम् अयमेव अर्थः तत्र गद्यं पद्यम् अपि मिश्रितं भवति ततः पूर्वमपि गद्यपद्ययोः मिश्रणं केषुचित् दृश्यते एव ग्रन्थेषु
वेदकालादारभ्यैव गद्यस्य पद्यस्य समयोजना दृश्यते। ऐतरेय ब्राह्मणे गद्यपद्योभयमयी रचना अस्ति। उपनिषत्सु अपि दृश्यते। यथा कठोपनिषत्सु प्रारम्भे एव तत्र अस्ति उषेह वै वाजश्रवसः सर्ववेदसंदुतौ तस्य ह पुत्रो नचिकेतो नाम आसा तं ह कुमारं सन्तं दक्षिणासु नीयमानासु श्रद्धाविवेश पीतोदका जठतृणा दुग्धदोहा निदिन्द्रिया अनन्द नाम तालोका तान् स गच्छति ता ददत्। तत्र पद्यात्मकः अंशः अपि अस्ति, गद्यात्मकः अंशः अस्ति। एवं गद्यस्य पद्यस्य च एकत्र सान्निध्यं वैदिके साहित्ये अपि दृश्यमानम् अस्ति। महाभारतेऽपि क्वचित् गद्यात्मिका रचना दृश्यते। श्रीमद्भागवत पुराणे दीर्घदीर्घाणां गद्यानां सान्निध्यम् अस्ति। एवं गद्यस्य पद्यस्य च मिश्रणं प्राचीनकाले एव आरब्धम् अस्ति। कथासु जातकमालादिषु गद्यपद्यमयं रचनाविशेषं पश्यामः। कथासु अपि कालान्तरे रूपके नाटकादिषु रूपकेषु गद्यं पद्यं च अस्ति। पात्राणां सम्भाषणे गद्येन सह पद्यानामपि श्लोकानामपि योजना दृश्यते। मध्ये मध्ये संस्कृतमपि वदन्ति तत्रत्य पात्राणि कथापात्राणि। परन्तु एतत् सर्वम् अन्यत् इति गण्यते। मिश्रकाव्यं मिश्रं श्रव्यं काव्यम् इति यदुच्यते तत् केवलं चम्पूकाव्यमेवेति आलङ्कारिकानां निर्णयः। तदनुसारेण व्यवहाराः भवन्ति। चम्पूकाव्यमेव मुख्यतया मिश्रकाव्यम् इत्युच्यते। गद्यकाव्येषु अपि तत्र तत्र द्वित्रा श्लोकाः स्युः। कादम्बरी प्रभृतिषु श्लोकाः दृश्यन्ते। द्वित्राः पञ्चशः वा श्लोकाः तत्र तत्र। परन्तु तद् न गण्यते। मुख्यतया तत्र गद्यात्मिका रचना अस्ति, अतः गद्यकाव्यम् इत्येव गण्यते। यत्र गद्यस्य पद्यस्य च समञ्जसं मिश्रणमस्ति तादृशस्यैव काव्यस्य चम्पूकाव्यम् इति संज्ञा अस्ति। एषा रचना संस्कृतसाहित्यस्य विशेषः। अन्यासु भाषासु ईदृशी रीतिः सामान्यरूपेण न दृश्यते। संस्कृतात् अन्यासु भारतीयभाषासु अपि एषा रचनारीतिः आगता। कन्नडभाषायामपि अस्ति, मलयाळभाषायामपि अस्ति गद्यपद्यमयी रचना। मणिप्रवाळम् इति भाषारचनारीतिरासीत्। मणिप्रवाळम् इत्युक्ते संस्कृतस्य प्रादेशिकभाषायाश्च मिश्रितं रूपम् इत्यर्थः। भाषा संस्कृतयोगो मणिप्रवाळम्। मणिप्रवाळस्य लक्षणं मणिप्रवाळं चेति इदं युज्यते चेत् अतीव मनोहरं भवति। एवं संस्कृतभाषा कन्नडभाषा च युज्यते चेत्
संस्कृतं मलयाळं च मिश्रितं भवति चेत् तद् अधिकं सुन्दरं भवति इति तदानीन्तनानां कवीनां मतं। तस्मात् ते संस्कृत मलयाळ अथवा संस्कृत कन्नड भाषा मिश्रणं कृतवन्तः। तादृशी मणिप्रवालशैथिलीम् आश्रित्य कृता रचना अपि पूर्वकाले आसीत्। संस्कृतकवीनां मनसि तु अन्यचिन्ता आसीत्। गद्यकाव्यम् अतीव प्रौढं भवति, मनोहरं च भवति, गाम्भीर्योपेतं च भवति। पद्यं तु सामान्यरूपेण मधुरतरं भवति, सुन्दरतरं भवति। मधुरतरस्य पद्यस्य प्रौढस्य गद्यस्य च समञ्जसं मिश्रणं भवति चेत् तद् अधिकं सुन्दरं भविष्यति, सुन्दरतरं भविष्यति इति ते चिन्ताम् अकुर्वन्। उक्तं च गद्यानुबन्धरसमिश्रितपद्यसूक्ति हृद्या हि वाद्यकलया कलितेव गीतिः। वाद्यकलया कलिता गीतिः इव हृद्या भवति गद्यपद्यमयी रचना। गीतिः अतीव सुन्दरतराय, संगीतं सर्वाकर्षकं भवति, अत्यन्तं सुन्दरं भवति। तेन सह वाचा यत् संगीतं प्रयुज्यते तेन सह उपकरणकृतं संगीतम् अपि योजयति चेत् उपकरणसङ्गीतेन अनुगतं सङ्गीतं मधुरतरं भवति। द्वयमपि मधुरमेव, द्वयोः मिश्रणं तु मधुरतरम् इत्युच्यते। तस्मात् आचार्याः वदन्ति हृद्या हि वाद्यकलया कलितेव गीतिः। वाद्यकलया कलिता सहिता आकलिता गीति इव गद्येन सहिता गद्येन मिश्रिता पद्यरचना हृद्यतरा भवति। एवं गद्यस्य सौकुमार्येण सह पद्यस्य गाम्भीर्यम् अपि मिलति चेत् तादृशस्य काव्यस्य असाधारणं वैभवं भवति, असाधारणं सौन्दर्यं भवति इति चिन्ता तेषां मनसि प्ररूढा आसीत्। तस्मात् ते गद्यस्य पद्यस्य च मिश्रणं कृतवन्तः। तादृशानां काव्यानां रचना च अत्र समारब्धा। गद्यमित्युक्ते मध्ये मध्ये विषयसूचनार्थं वाक्यानां प्रयोगः भवति, वाचकानां प्रयोगः। तदन्यत् ततोपि विशिष्टं गद्यम् अस्ति। कीदृशं गद्यं? सुदीर्घं गद्यं। दीर्घदीर्घैः समस्तपदैः उपयोगं दीर्घं वाक्यं। तत्र बहूनि वाक्यांशानि भविष्यन्ति, बहूनि विशेषणानि भवन्ति। तादृशानां बहूनां विशेषणानां बहूनां वाक्यांशानां च योजनया सुदीर्घं गद्यं भवति। एषा रीतिः गद्यकाव्यकारैः पूर्वं परीक्षिता वर्तते। सुबन्धुप्रभृतीनां, दण्डीप्रभृतीनां, बाणभट्टप्रभृतीनां रचनासु ईदृशी रीतिः दृश्यते एव। बाणभट्टः यदा लिखति तदा दीर्घदीर्घाणां वाक्यानां योजना क्रियते।
तस्य दैवं यतस्य सम्प्रत्यभिप्रकटो बलक्ष्यमाणपूर्ववृत्तान्तस्य अगस्त्याश्रमस्य नातिदूरे जलनिधिपानप्रकुपितवरुणोत्साहितेन अगस्त्यवत्सरा तदाश्रमसमीपवर्त्यवरैव वेधसा महाजननिधिरुत्पादिता अम्बुरुहमधुपानमत्तकलहंसकादिनीकृतकोलाहलम् अनिलोल्लासितकल्लोलशिखरचीकरारब्धदुर्दिनम् उदवासितावसानं देवतार्चनोपयुक्तकुसुमाभिर् लतामण्डपस्थितशिखण्डिमण्डलारब्धताण्डवाभि अनेकपरिमलवाहिनीभिर्वनराजिभिर्वरुत्ततीरम् इत्यादि कादम्बर्यादिषु वयं पठामः। सुदीर्घाणां समस्तपदानां प्रयोगः अस्ति। गद्यकाराः एवं मन्यन्ते ओजः गद्योचितः ओजो गुणस्य गद्ये प्रामुख्यम् अस्ति। यत्र ओजो गुण प्रधान रचना वर्तते तस्य तत्र तादृशस्य काव्यस्य अधिक प्रौढिः भवति। ओजः नाम किम्? ओजः समासभूयस्त्वम् एतद् गद्यस्य जीवितम् इत्याचः। ओजो गुणस्य अर्थः यत्र समासभूयस्त्वम् अस्ति तदेव ओजो गुणप्रधानम् इति वदामः। दीर्घ समासानां योजने समस्तपदानां योजने श्रुतमात्रे छात्राः भीताः भवन्ति। बालकाः ओ कीदृशोऽयं महाप्रपञ्चः घोरमिदं काननं तत्र प्रवेशः दुष्करः स्यात्। अतः ये बालकाः सन्ति तेषां कृते ईदृशानां वाक्यानां गद्यानां परिचयः दुष्करः भविष्यति। परन्तु तेभ्योऽपि एतत् वक्तव्यं न भेदव्यं, क्लेशः नास्ति। तत्रापि अनुप्रवेशः सुकरः एव। कथं सुकरः भवति? यदा दीर्घसमासमयानां वाक्यानाम् अर्थचिन्तनं भवति। कीदृशोऽयं समासः, तत्र कति पदानि सन्ति, कथं वा तत्रत्यानां पदानां योजना इति ज्ञाते सर्वं ललितं भवति, सरलं भवति। विशेषणविषये चिन्तयामः। एकेन कविना वैकुण्ठाभिधानस्य लोकस्य वर्णनावसरे प्रयुक्तम् एकं विशेषणं पश्यामः। वैकुण्ठाभिधानं लोकमालोकयानं चक्रम् इति अन्ते उक्तमस्ति। तत्र विशेषरूपेण कविना प्रयुक्तम् एकं पदं परिघोदर परिभासुर सरसीरुह परिमेदुर मधुरोरुपदर मानस मधुपारव मुखरीकृत हरिदन्तरम् एकपदमस्ति। तत्र सर्वाण्यपि पदानि प्रायेण परिचितानि, सरलानि। परन्तु यदा दीर्घसमासमयस्य पदस्य प्रयोगः क्रियते तदा बालकाः परिभ्रान्ताः भवन्ति। घोरो इदं काननं, कथं वा तस्मिन् कानने प्रविशामः? महावृक्षाः सन्ति, लतानिकुञ्जानि सन्ति, तन्मध्ये कथं प्रवेशसुकरः स्यात्? वस्तुतः तत्र किमस्ति? कानि कानि पदानि सन्ति? परिघ, उदर, परिभासुर, सरसीरुह, परिमेदुर, मधु, लोलुपतर, मानस, मधुप, आरव, मुखरीकृत, हरिदन्तरम्। सरलानि एव पदानि। परिघं, दुर्गाणां बहिः परिघानि भवन्ति, सर्वेषामपि दुर्गाणाम् एव। तस्मात् तद् जलपूर्णं भवति। तस्मात् जलपूर्णेषु
പരിഖേഷു പരിഗോദരേഷു സരസീരുഹാനി കമലാനി വികസനം. സ്വാഭാവികം. എത്ര കമലാദീനി കുസുമാനി സന്തി തത്ര സുഗന്ധഃ ഭവിഷ്യതി. താച്ച ഗന്ധഃ അതീവ പരിമേതുരഃ ഭവതി, അതീവ ഹൃദ്യഃ ഭവതി. താദൃശ സുഗന്ധേന മധുപാः ആകൃഷ്ടാः ഭവन्ति. മധുപാ മധുകരാ ഭ്രമരാः ആകൃഷ്ടാः. तथा आकृष्टाः ये मधुपाः तत्र आगच्छन्ति तेषां शब्देन झङ्कारेण स प्रदेशः मुखरितः भवति. स्वाभाविकम्. एवं तेषां झङ्कारेण शब्देन मुखरीकृताः भवन्ति तद् दिगन्तराः. एवञ्च परिगोदरेषु परिभासुराणि ये सन्ति सरसीरुहाणि कमलानि तेषां परिमेरुराः ये गन्धाः सन्ति, ये यद् मधु अस्ति तत्र लोलुपतरे तत्र अतीव लोलुपतया तत्र अतीव कुतुबितया ये तत्र आगच्छन्ति भ्रमराः मधुकराः तेषाम् आरवः भवत्येव. तादृशेन भ्रमराणां झङ्कारेण मुखरितं हरितन्तरं यत्र अस्ति तादृशं भवति वैकुण्ठाभिधानं लोकम्. तादृशस्य वैकुण्ठस्य दर्शनं भवति. अवाङ्मनसगोचरं भवति वैकुण्ठं. तस्य वर्णना एवं विधैः शब्दैरेव. एकेन विशेषणेन कविः सन्तृप्तो न भवति. अतः तेन पुनरपि तादृशानां विशेषणानां योजना क्रियते. श्यामतुलसीगावरसुखनिषन्न परमर्षि परिषदुद्धुष्यमाण पुरुषसूक्तानि विविधसूक्तम्. तत्र श्यामतुलसिकाः निबिडतया. श्यामतुलसिका वनानि सन्ति. तादृशेषु श्यामतुलसिका वनेषु निषण्णाः सन्ति परमर्षयः समादरणीयाः श्रेष्ठाः ऋषिवर्याः. तैः उद्धुष्यमाणमस्ति पुरुषसूक्तादीनि विविधानि विशिष्टानि सूक्तानि. तादृशैः सूक्तैः भगवतः वैकुण्ठस्य विष्णोः अपदानं गीयमानम् अस्ति इत्युक्ते श्यामतुलसिकावन सुखनिषन्न परमर्षि परिषद उद्धुष्यमाण पुरुषसूक्तादि विविध सूक्तम्. सर्वे परिचिताः अस्माकं पदानि सर्वाण्यपि पदानि अस्माकं परिचितानि. श्याम परिचितमेव, तुलसिका परिचितमेव, वनं परिचितमेव, सुखं परिचितमेव, निषण्ण परिचितमेव, परमर्षय परिचिता एव. तेषां परिषद् सभा सङ्घा परिचितमेव. तैः उद्धुष्यमानं प्रकीर्त्यमानम् उच्चैः उद्घोष्यमानं सूक्तम्. कीदृशानि सूक्तानि? पुरुषसूक्तादीनि सूक्तानि. सहस्रशीर्षः पुरुषः इति वयं सर्वे जानीमः. तादृशानां पुरुषसूक्तप्रभृतीनां बहूनां सूक्तानां पुनः पुनः उच्चारणं क्रियते येभिः परमर्षिभिः. ते कुत्र उपविशन्ति?
वैकुण्ठलोके यानि यानि सन्ति श्यामतुलसिकावनानि तत्र उपविशन्ति। एवं श्यामशब्दस्य, तुलसिकाशब्दस्य, वनशब्दस्य सर्वेषामपि तादृशानां शब्दानां परिचयः अस्माकम् अस्ति, छात्राणामपि अस्ति। परन्तु यदा एतत् सर्वं मिलित्वा एकपदं जायते तदा ते विभ्रान्ताः भवन्ति। अतः स्पष्टया रीत्या उच्चारणं करणीयं। पदानां विश्लेषणं यत्र यत्र आवश्यकं तत्र तत् कृत्वा विग्रहपूर्वं व्याख्यानं करणीयम्। एवं क्रियते चेत् प्रौढानि गद्यानि अपि सरलानि भवन्ति। नो चेत् इन्द्रजालमिदं महावनमिदं घोरमिदम् इति ते वदन्ति। एतादृशानां गद्यानां प्रयोगे चम्पूकाव्यकाराः सिद्धाः समर्थाश्च आसन्। मध्ये मध्ये लघूनां वाक्यानां योजनम् अपि ते कुर्वन्ति। यत्र वर्णनाया आवश्यकता अस्ति तत्र एवं विस्तृता वर्णना दृश्यते। यत्र लघूनां वाक्यानाम् आवश्यकता अस्ति तत्र लघूनि वाक्यानि प्रयुक्तानि दृश्यन्ते। यत्र प्रौढया रीत्या विषयावतरणं करणीयम् अस्ति तत्र पद्येषु अपि एतादृशी रीतिः दृश्यते। ललितानि पदानि, ललितानि पद्यानि च सन्ति। मध्ये मध्ये प्रौढानां पद्यानाम् अपि प्रयोगः दृश्यते। इदमुक्तं भवति। गद्यकाव्यं पद्यकाव्यं च यादृशीं रचनां स्वीकृत्य अग्रे गच्छन्ति तया एव रीत्या चम्पूकाव्यान्यपि गच्छन्ति। यत्र प्रौढानां पदानाम् आवश्यकता अस्ति तत्र तत् प्रयुज्यते। यत्र सरलानां प्रयोगः आवश्यकं भवति तत्र तत् प्रयुज्यते। द्वयम् अभ्यस्ति। एतयोः मेलने कापि निश्चिता रीतिः नास्ति। कुत्र कुत्र गद्यं प्रयोक्तव्यं, कुत्र कुत्र पद्यं प्रयोक्तव्यम् इति विषये कोऽपि निर्बन्धः कुत्रापि न दृश्यते। सामान्यया रीत्या चिन्त्यते चेत् उभयोः समञ्जसं मिश्रणं भवति। तेषां संख्या अपि प्रायेण तुल्या दृश्यते प्रसिद्धेषु चम्पूकाव्येषु। केषुचित् चम्पूकाव्येषु गद्यानाम् आधिक्यं दृश्यते, केषुचित् पुनः पद्यानाम् आधिक्यं दृश्यते। सामान्येन इदं वक्तुं शक्यते यत् सर्वत्रापि गद्यं पद्यं च तुल्यं भवति। सामान्यरीत्या कोऽपि नियमस्तत्र नास्ति, न दृश्यते। एवं चम्पूकाव्यरचनां निरताः आचार्याः चम्पूकाव्यं मिश्रकाव्यान्तर्गतम् इति मन्यन्ते। आलङ्कारिकाः अपि तथा एव मन्यन्ते। तस्मादेव तैरुक्तं गद्यं पद्यं च मिश्रं च काव्यत्रयं। पुनरुक्तं गद्यपद्यमयी काचित् चम्पूरित्यभिधीयते। काचित् चम्पू इति रचनारीतिः अस्ति इति यदा आचार्यदण्डी वदति तदा किं ज्ञातव्यम्? आचार्यस्य काले चम्पूकाव्यानां तथाविध प्रचारः नासीत्। काचिदस्ति, काचित् श्रूयते इत्येव, अस्ति इति श्रूयते इत्येव। प्रचुरे प्रचारे नासीत् तस्मिन् काले चम्पूकाव्यानि। कालान्तरे तस्य
प्रचारः इदानीम् उपलभ्यमानानां चम्पूकाव्यानां मध्ये प्राचीनतमं भवति त्रिविक्रमभट्टविरचितं चम्पूकाव्यम् इति मन्यन्ते इतिहासकारः। त्रिविक्रमभट्टस्य कालः दशमशताब्दे नवमशताब्दस्य अन्ते वा इति इतिहासकाराणां मतम् अस्ति। ततः पूर्वं चम्पूकाव्यानि नासन् इति वक्तुं न शक्यते। उपलब्धानि इति वदामः। महाराजाः अवदानानां लेखनं कृतवन्तः। तत्र तैः गद्यस्य पद्यस्य च मिश्रणं कृतं दृश्यते। प्रशस्तयः सन्ति, राज्ञां प्रशस्तयः। तत्र गद्यपद्यमिश्रणम् अस्ति। तस्मात् एतत् ज्ञातुं शक्यते जनसामान्यमध्ये एषा रचनारीतिः परिचिता आसीत्। यस्य परिचयः जनस्य नास्ति तस्य प्रयोगः जनमध्ये न क्रियते। यद् राजा लिखति तत् जनानां कृते एव। जनाः पठन्तु जानन्तु इति कृत्वा विलिखन्ति। तस्मात् तेषां प्रशस्तिरूपासु रचनासु सामान्यान् साधारणान् जनान् उद्दिश्य यत् विलिखितं भवति तत् सर्वं तस्मिन् काले या रीति प्रचलिता अस्ति तदनुसारेण। अतः इदं ज्ञातुं शक्यते प्राचीने काले एव गद्यपद्यमयस्य रचनाविशेषस्य जनमध्ये प्रचारः आसीत्। त्रिविक्रमभट्टमहाशयेन चम्पूद्वयं विलिखितम् आसीत्। नलचम्पू इति एकं काव्यं। नलचम्पू इत्यस्य दमयन्ती कथा इति नामापि अस्ति। वयमेकमेव नलचम्पू। पुनरस्ति तेनैव विलिखितं मदालस्य चम्पू इत्यादि बहूनि चम्पूकाव्यानि तदनन्तरम् आगतानि सन्ति। मुख्यतया प्रथमं चम्पूकाव्यम् इति कृत्वा नलचम्पू एव गण्यते। तदनन्तरं यशस्तिलकचम्पू, जीवन्धरचम्पू, महाभारतचम्पू, भागवतचम्पू, भोजराजविरचितं सुप्रसिद्धं रामायणचम्पूकाव्यम् इत्यादीनि बहूनि चम्पूकाव्यान्यागतानि। तत्रापि एकः विशेषः अस्ति। चम्पूकाव्यानां मध्ये अधिकांशानां रचना दक्षिणभारते जाता। दक्षिणभारते अस्य अधिकः प्रयोगः दृश्यते। आन्ध्रप्रदेशे, कन्नडप्रदेशे, तमिळुनाडुप्रदेशे, केरलप्रदेशे च बहूनि चम्पूकाव्यानि सन्ति। तत्रत्य कविभिः तस्मिन् विषये अधिका श्रद्धा दत्ता दृश्यते। एवं चम्पूकाव्यानां रचना विषये, काल विषये दशमशताब्दादारभ्य आरभ्य तस्मिन् कालविशेषे मुख्यतया 15 शतकादारभ्य 18 शतकपर्यन्ते काले अधिकांशानां रचना कृता। तैः चम्पू इति, चम्पूकाव्यम् इति, चम्पूप्रबन्धः इति च संज्ञाः प्रयुक्ताः दृश्यन्ते। द्युत्राः कवयः तत्र
चम्पूकाव्यं चम्पू इति ह्रस्वरूपेण अपि उक्तवन्तः केरळीयेन प्रथितयशसा नारायणीयादीनां काव्यानां प्रक्रियासर्वस्वादीनां प्रौढानां शास्त्रग्रन्थानां च कर्त्रा मेल्पुत्तूरु नारायणभट्टपादेन स्वकीये राजसूय चम्पूकाव्ये प्रारम्भे प्रस्तावनारूपेण एवं विलिखितं दृश्यते गोविन्दमानन्दरसैकसान्द्रम् आवन्द्य नारायणभूसुरेन्द्र निर्माति धर्मात्मज राजसूय संपन्मयं सम्प्रति चम्पूकाव्यम् नारायण भट्टपाद नाम कवि आनन्दरसैकसान्द्रं भगवन्तं गोविन्दं प्रणम्य धर्मराजस्य युधिष्ठिरस्य राजसूय कथाम् आलम्ब्य चम्पूकाव्यं लिखति राजसूय संपन्मयं सम्प्रति चम्पूकाव्यं निर्माति इत्यर्थः निर्माति चम्पूकाव्यं धर्मात्मज राजसूय संपन्मयं चम्पूकाव्यं तत्र चम्पूकाव्यमिति ह्रस्वरूपेणापि प्रयुक्तं दृश्यते सामान्यतया रीत्या चम्पू इति ऊकारान्त स्त्रीलिङ्गे एव शब्दः प्रयुक्तः दृश्यते चम्पूकाव्यम् इत्यपि वक्तुं शक्यते केरलराज्ये चम्पूकाव्यानाम् अन्यत् प्राधान्यं सामान्येन सर्वत्रापि दृश्यकाव्यत्वेन रूपेण चम्पूकाव्यं प्रचलितम् अस्ति केरलेषु तु अन्यदपि प्राधान्यम् अस्ति अन्यम् अपि स्थानं दत्तं दृश्यते चम्पूकाव्यस्य तत्र श्रव्यकाव्यपदात् दृश्यकाव्यं पदं प्रति चम्पूकाव्यं गच्छति सामान्येन दृश्यकाव्यम् इत्युक्तं गद्यं पद्यं सामान्येन श्रव्यकाव्यम् इत्युक्तं तत्र श्रव्यकाव्यान्तर्गतं गद्यकाव्यं पद्यकाव्यं मिश्रं च त्रयमेव श्रव्यकाव्यान्तर्गतं भवति इति सामान्येन वक्तुं शक्यते केरलराज्ये तु दृश्यम् अपि भवति कथमेन तत्र हैन्दवदेवालयेषु अतिप्राचीनकालात् आरभ्यैव इतिहासानां पुराणानां च पठनं प्रवचनं च आसीत् प्रतिदिनं रामायण महाभारतादीनां तथा भागवत शिवपुराणादीनां पठनं व्याख्यानं च क्रियमाणम् आसीत् अतिप्राचीने काले केवलं पठनमात्रमेव आसीत् पुनः सामान्यजनानां कृते व्याख्या अपि आरब्धा संस्कृतभाषायाः प्रचारः क्रमशः लुप्तप्रायः जातः तस्मात् केवल संस्कृतमूलपाठनेन कार्यं सम्यक् प्रचलति अतः भाषाम् आश्रित्य कैरळीम् आश्रित्य व्याख्या अपि करणीया इति चिन्तया तत्र व्याख्यानमपि आरब्धं मूलं पठति तस्य व्याख्यानं करोति सामान्यः अर्थः एव
कालान्तरे तत्रापि परिष्कारः न केवलं सामान्यस्य अर्थस्य विवरणमात्रमेव पर्याप्तम् अधिकः अंशः अत्र योजनीयः तादृशेन विस्तृतेन व्याख्यानेन जनानाम् उद्बोधनं भविष्यति ते सदाचारोन्मुखा करणीया धर्मोन्मुखा करणीया भक्तेः प्राधान्यं तेभ्यः प्रदातव्यम् अतः धर्मस्य सदाचारस्य भक्तेश्च प्रचारार्थं विस्तृतं व्याख्यानम् क्रमशस्तत्र कलात्मिका काव्ययोजना कलारूपेण काव्यव्याख्या कोऽपि नटः रङ्गं प्रविशति निश्चिते अवसरे निश्चिते स्थाने प्रदीप्तस्य दीपस्य पुरस्थित्वा लघुना वेशभूषादिना सह रङ्गं प्रविश्य श्लोकानां गद्यानां च उच्चारणं कृत्वा सरसया रीत्या व्याख्यानं श्लोकं गद्यं च सर्वं संस्कृतम् आश्रित्यैव क्रियमाणं व्याख्यानं तु मलयाळभाषाम् आसीत् एषा रीति प्रयोगे आगता पाठकम् इति तस्य कलायाः पाठकम् पाठक नाम नटः पाठकः रङ्गभूमिम् आगत्य सज्जनसदसि भक्तिप्रधानस्य धर्मप्रधानस्य पुराणभागस्य व्याख्यानं करोति क्रमेण आचार्यैः चिन्तितम् इतिहासे सर्वं सङ्ग्रहेण क्रियमाणम् अस्ति सारसङ्ग्रह्य सारमात्रेण जनाः उद्बोधिताः न भवेयुः तेषां कृते विस्तृतं विवरणम् आवश्यकमस्ति तस्मात् काव्यस्य प्रयोगं कुर्मः अतः तैः इतिहासपुराणादीनां स्थाने चम्पूकाव्यानां योजना तत्र गद्यमपि अस्ति पद्यमपि अस्ति द्वयमपि मिलित्वा गच्छति चेत् हृद्यतरं भविष्यति इति चिन्तयित्वा गद्यपद्यात्मकस्य चम्पूकाव्यस्य तादृशेषु देवालयसम्बद्धेषु रङ्गेषु प्रयोगः आरब्धः तथा च तदनुकूला शैली तैः आविष्कृता श्लोकानाम् उच्चारणे गद्यानाम् उच्चारणे च विशिष्टा कापि शैली तैः आविष्कृता प्रयुक्ता तत्र पाठकस्य अयं क्रमः सामान्येन वदामि कश्चन नटः रङ्गभूमिम् आगच्छति तत्र प्रज्वलितं दीपं स्थापितं प्रज्वलिता दीपः स्थापितः भवति तस्य दीपस्य पुरतस्थित्वा सः प्रथमम् एकं मङ्गलश्लोकं पठति एकं वा तदधिकं वा भवति प्रथमं मङ्गलश्लोकस्य पाठः तदनन्तरं पीठिकारूपेण पीठिका इत्युच्यते आमुखरूपेण प्रस्तावनारूपेण
किञ्चित् सूच्यते। तत्र अयं विषयः पुरुषार्थानां प्राधान्यं, पुरुषार्थसम्पादने सर्वैरपि सज्जनैः यत्नः करणीयः। पुरुषार्थसम्पादनार्थं भगवतः अनुग्रहः प्राप्तव्यः। ईश्वरानुग्रहसिद्ध्यर्थम् उपासना करणीया। उपासनाविषये च चिन्त्यमाने देवालयेषु आराधनाक्रमः अस्ति, सः सुकरः भविष्यति इत्युच्यते। तत्र किं किमस्ति? प्रतिमार्चनमस्ति, नामसङ्कीर्तनमस्ति, स्वरूपध्यानमस्ति, कथाख्यानमस्ति, कथाश्रवणमस्ति, स्तोत्रादीनि सन्ति। तेषां मध्ये कथाख्यानस्य, ईश्वरकथाख्यानस्य प्रामाण्यं प्राधान्यं च अस्ति इति सूच्यते। तर्हि कीदृशी कथा वक्तव्या? भक्तिप्रधाना कथा। कथाश्रवणेन जनानां मनसि भक्तिभावः उद्भूतः, तेन सह धर्मबोधः भविष्यति। एवं भक्तेः सिद्ध्यर्थं, धर्मबोधस्य सिद्ध्यर्थं भगवत्कथाश्रवणम् अवश्यम् आवश्यकमेव इत्युच्यते। शास्त्रानुसारेण अपि तदेव समर्थ्यते। श्रवणं, कीर्तनं, विष्णोः स्मरणं, पादसेवनम् इत्यादि यदुच्यते तत्र प्रथमं स्थानं कस्य? श्रवणस्य। तुद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशवस्तन्वती इत्युच्यते। भगवद्भक्तिः अक्लेशतः सिद्ध्यति। कथं? कथारसामृतझरी निर्मज्जनेन, कथा प्रवाहे यदा वयं निर्मग्ना भवामः तदा तेन निमज्जनेनैव वयं परिपूताः, परिशुद्धाः, धर्मोत्सुकाः, भक्त्युपेताः भविष्यामः इति। तस्मात् कथाश्रवणस्य प्राधान्यमस्ति, प्रामुख्यमस्ति इति सूच्यते। तादृशकथाश्रवणार्थम् अवसरः दीयमानः अस्ति। अत्र गुरूणाम् अनुग्रहेण अयं जनुः भगवत्कथाख्याने दत्तश्रद्धः अस्मि, भवन्तः शृण्वन्तु, अनुगृह्णन्तु इति प्रार्थनारूपेण, आमुखरूपेण सूचयित्वा कथाकथनं प्रारभ्यते। तत्रापि प्रथमं कथायाः कः भागः स्वीकृतः अस्ति, कीदृशोऽयं प्रसङ्गः, तत्र किं सम्भवति, अथवा कः कं किं वदति इति सूचयति। तादृशसूचनानन्तरं कथाख्यानं प्रारभ्यते। तत्र वर्णनापि भवति, सम्भाषणमपि भवति, उक्तिप्रत्युक्तिरूपेण वाग्वादादीनाम् अवतरणमपि भवति, भक्तिप्रधानानाम् अंशानाम् अवतरणं भवति, सम्भाषणे सरसतापादनार्थं हास्य परिहास्यादीनां मिश्रणं भवति, परिहासाः अपि प्रयुज्यन्ते। ये सदस्य उपविष्टाः सन्ति सभाजनाः तान् उद्दिश्यापि वदन्ति मध्ये अत्र दुर्योधनः उपविष्टः अस्ति, पृच्छामस्तं। तर्हि सः दुर्योधनो भवति, अत्र रावणो अस्ति,
तस्य निर्णयः कीदृशोऽस्ति विगतोऽस्ति अनुचितोऽस्ति इति परिहासपूर्वं वदन्ति स च पुरुषः कदाचित् अनुचितानां कार्याणां कर्ता भवति स्वकीयजीविते यदा अत्र तत् सूच्यते तत् श्रुत्वा स एवं मामुद्दिश्य वदति मयापि बहवः अपराधाः कृताः सन्ति एवं तर्हि तस्य फलं किम् एवं परिहासेन रञ्जिताः सहृदयाः स्वयम् आत्मानम् उद्दिश्य चिन्तां करोति मया एव कृतम् अस्ति मयापि अपराधः कृतः अस्ति यथा रावणेन कृतं यथा वा दुर्योधनेन कृतं तस्मात् मयापि स्वकीयजीविते एतादृशानां दोषाणां परिहारः करणीयः एव सामूह्य परिष्कारस्य धर्मस्य विषयः सरसया रीत्या एवं क्रियते तेषां मनसि एतत् सर्वं सङ्क्रमितं भवति एषा प्रक्रिया न तु कोऽपि साक्षात् एवं भवति भवान् तत् परित्यजतु तथा न करोतु एवं करोतु इति अर्थतः सर्वं सिद्धं भवति एषा काव्यानां रीतिः कलाविशेषाणां रीतिः तत्र भक्तेः उद्रेकः यथा भवति तदा सहृदयानां मनसि भक्तिभावः भवति एवं भक्ते सदाचारस्य संस्कारस्य उद्बोधनम् अपि कलामाध्यमेन क्रियमाणं भवति एषा प्रक्रिया पुनरपरम् अस्ति कूत्तु इति चाक्यार् कूत्तु अपरकलाविशेषः तत्रापि आख्यानं प्रायेण एतादृशम् एव तत्रापि चम्पूकाव्यानामेव अवतरणं क्रियते श्लोकानां पद्यानां गद्यानाम् उच्चारणं प्रायेण एवमेव तत्र तु वेषविधानस्य आधिक्यम् अस्ति वेषविधानम् ईषत् परिष्कृतं वेषस्य दर्शनमात्रेण एव हास्यरसप्रतीतिः जायते विकृतोऽयं वेषः इति चिन्ता जनानां मनसि जायते हास्यरसस्य आधिक्यम् अस्ति तस्मादेव तादृशं वेषं स्वीकृतमस्ति विदूषकः अस्ति किल नाटकेषु तस्य वेषविधानं विदूषकः कीदृशः भवति नाटकशास्त्रेषु उक्तमस्ति विकृताङ्गवचो वेषय्ये हास्यकारी विदूषकः विदूषकः हास्यकारी कैः हास्यं जनयति विकृतये अंगैः विकृतये वचोभिः विकृतये वेषयैः एवं वेषैः भूषणैः वचनैः सर्वैरपि सः विकृतः भवति तदेव हास्यरसद्योतनार्थं समुचितम् तस्मात् वेषविधाने भेदः अस्ति अस्यां कलायां तस्याः कलायाः नाम चाक्यार्कूत्तु इति तत्र वाद्यस्य प्रयोगः अपि अस्ति मुरजाख्यं वाद्यमस्ति बिळाव् इत्युच्यते कैरळि बृहदाकारं वर्तते वाद्योपकरणं तस्य मुखं चर्मणा आच्छादितं भवति पूर्वकाले मृदा निर्मितम् आसीत् इदानीं तु ताम्रलोहनिर्मितं प्रयुज्यते पुराकाले एव
ताम्रेण अस्य वाद्योपकरणस्य निर्माणम् आरब्धम् आसीत्। अतिप्राचीने काले मृदा एव क्रियमाणम् आसीत् इत्युच्यते। मृदा अथवा मृत्तिकया अथवा ताम्रलोहेन बृहदाकारं वाद्योपकरणं निर्मितं। तस्य मुखं चर्मणा आच्छादितं। तदुपरि पाणिद्वयेन वादनं कालानुसारेण। तादृशवादनेन सह रङ्गं प्रविष्टः नटः अङ्गचलनेन सभावन्दनादिकं करोति। नृत्यरूपेण केवलम् अङ्गचलनं पादन्यासः पादन्यासविशेषाः सन्ति रङ्गमध्ये। तदनन्तरं सः कथाकथनं कर्तुम् उद्युक्तः। कथाकथनपूर्वं प्रस्तावनारूपेण आमुखरूपेण पुरुषार्थचतुष्टयस्य तस्य प्राधान्यस्य ईश्वरोपासनस्य च कार्यं सूचयति। सर्वेषामपि रक्षा करणीया अस्ति। सर्वे शान्तिं वाञ्छन्ति, सर्वे सुखं वाञ्छन्ति, सर्वे रक्षां वाञ्छन्ति। कः रक्षां प्रदातुं समर्थः? रक्षाप्रदाने कः समर्थः? राजा, प्रभुः, अन्ये च बहवः सन्ति, परन्तु महति सङ्कटे जाते ते समर्थाः। तत्र समर्थः एक एव अस्ति। कः? सर्वेश्वरः। तस्मात् कः अत्र रक्षिता भवति? रक्षकः कः? नट एव पृच्छति। एक एव नट अस्ति, स एव पृच्छति, स एव समाधानं वदति इति प्रश्नोत्तररूपेण सम्भाषणरूपेण एकाभिनयरूपेण एतत् सर्वं प्रचलति। स प्रथमं पृच्छति, तर्हि कः रक्षकः भवति? उत्तररूपेण वदति, किं सन्देहः, भगवान् श्रीनारायण एव रक्षकः अथवा भगवान् परमेश्वरः एव रक्षकः भवति, अथवा श्रीरामचन्द्रः एव रक्षकः भवति, श्रीकृष्णः एव रक्षकः भवति इत्यादि। तेन किं सूचितं भवति? यदि नटः रक्षकः परमेश्वरः इति वदति तर्हि तस्य अयम् अर्थः। अद्य अत्र प्रतिपाद्यमाना कथा परमेश्वराश्रिता इति। नारायणाश्रिता कथा तर्हि नारायणः रक्षकः इति सूचयति। एवं तादृशसूचनानुसारेण कथायाः प्रारम्भं करोति। परमेश्वरः रक्षकः। तस्मात् परमेश्वरसम्बद्धा कापि कथा तत्र प्रारभ्यते। एका कथा विस्तरेण एकस्मिन् दिवसे वक्तुं न शक्यते किल। पार्वती स्वयंवर कथा वर्ण्यते चेत् सप्तभिः दिनैः तस्य अवतरणं भवति चेत् एकस्मिन् दिने एकः एव प्रसङ्गः तत्र आनेतव्यः। तस्मात् नटः कः सन्दर्भः, कः कथासन्दर्भः इति सूचयति सम्भाषणमाध्यमेन। तत्र कः वा प्रथमं प्रविशति इति सूचयति, किं वा वदति इति सूचयति, कम् उद्दिश्य वा वदति इति सूचयति। एवम् आमुखरूपेण कथासन्दर्भस्य, कथापात्रस्य, श्लोकस्य, वाक्यस्य, तत्र सन्निहितानां पात्राणां च सूचना। अतः सदस्याः सर्वे तदर्थं तच्छ्रवणार्थं सन्नद्धाः, सिद्धाः, समर्थाः भवन्ति। इदानीं भगवतः श्रीरामचन्द्रस्य
कथा उच्यते भगवतः आञ्जनेयस्य कथा उच्यते आञ्जनेयः सभां प्रविशति रावणस्य इयं सभा तत्र आञ्जनेयः रावणं पश्यति रावणं प्रति वदति इति व्यक्ता सूचना अस्ति तस्मात् क्षणिकेव सर्वं ज्ञातुं शक्यते एषा रीतिः काव्यद्वये प्रयुक्ता तत्र च पद्यानां रचनानन्तरं पद्यानां पठनानन्तरं गद्यानां पठनानन्तरम् अन्वयमुखेन आकाङ्क्षासहिता व्याख्या क्रियते किमुक्तम् एवम् उक्तमस्ति ओ किम् एवं वदति भवान् मया न ज्ञातमस्ति एवमेतत् इत्यादि परस्परसम्भाषणरूपेण एक एव नटः वदति यः पृच्छति स एव उत्तरं वदति परन्तु श्रवणे अन्यैव प्रतीतिः पृच्छकः अन्यः उत्तरदाता अन्यः इति तत्र भाषाप्रयोगे शब्दप्रयोगे उच्चारणभेदे काकूनां सन्निवेशे मुद्रादीनां प्रयोगे अङ्गचलने च विभिन्ना रीतयः सन्ति तादृश शरीरभाषामाध्यमेन भाषामाध्यमेन च एतत् सर्वं क्रियते जनाः तदवगच्छन्ति उच्चारणेपि शैली विशेषा अस्ति यस्य भावस्य अवतरणं करोति तदुचितं भवति श्लोकोच्चारणं भक्तिप्रधानस्य श्लोकस्य उच्चारणे एका क्रुद्धस्य कस्यापि वदने अन्या दीनस्य करुणार्द्रस्य वचने रीतिरन्या एवं रीतयः सम्प्रवर्तिताः सन्ति तदनुसारेण उच्चारणम् अवधारिकारूपेण आमुखरूपेण सन्दर्भसूचना व्याख्यानेपि अन्वयमुखेन अन्वयक्रमेण पदानां निर्धारणं तस्य व्याख्यानं पदानां वैशिष्ट्यं तदन्तर्गतम् अर्थान्तरं च सूच्यते यत्र एकस्यैव शब्दस्य अर्थद्वये प्रयोगः अस्ति अर्थद्वयमपि वक्तव्यं भवति पण्डितैः आचार्यैः क्रियमाणमासीत् एतत् सर्वं पण्डितवरेण्याः एव पूर्वकाले एतादृशानां कलाविशेषाणाम् अवतरणे सिद्धाः आसन् इदानीं तु कथा अन्या जाता अस्ति तद् अहं न वच्मि सर्वेषु विषयेषु स्थितिः परिणता वर्तते किल इदानीं ये सन्ति रङ्गे ते सर्वेपि तथाविधाः इति वक्तुं न शक्यते रीतिः परिणता वर्तते संस्कृतस्य या स्थितिः इदानीम् अस्ति तस्याः प्रकाशः रङ्गमञ्चे भवति पूर्वं परमाचार्याः वदन्तः आसन् शृण्वन्तः अपि महापण्डिताः आसन् इदानीं तु ये वदन्ति तेपि न जानन्ति ये शृण्वन्ति तेषां कथा तु किं वक्तव्या एकं श्लोकं पठति यत्किञ्चित् वदति इति रीतिः आगता अस्ति सा अन्या कथा मया तु परम्परागतया रीत्या यद् प्रचलिता अस्ति तदाश्रित्य तत्र केरलराज्ये एतादृशानां बहूनां चम्पूकाव्यानां रचना अनेनैव कारणेन कृता लङ्घ्यप्रयोगः अस्ति तस्मात् नटानां कृते
नूतनानां प्रबन्धानां काव्यानाम् आवश्यकता अस्ति। नूतनं काव्यम् अस्तु इति कृत्वा कवयस्तत्र कृतप्रयत्नः। नाट्याचार्याः अपि प्रार्थनां कुर्वन्तः आसन्। भवान् इमं कथामाश्रित्य एकं चम्पूकाव्यं लिखतु, रङ्गे प्रयोक्तुम् इच्छामः, करोतु कृपया इति कवयप्रार्थनाम् इति आचार्याः प्रार्थनां कृतवन्तः आसन्। कवयः अपि नटानां कृते सुहृदां कृते काव्यरचनां कृतवन्तः आसन्। एका कथा अस्ति, समयः किम् गच्छतु अग्रे। एकः नटः रामायणकथावतरणे निरतः आसीत्। तन्मध्ये तेन उक्तं कर्णनासिकाच्छेदानन्तरं रावणस्य समीपम् आगतवती शूर्पणखा। तस्याः नासिका नास्ति इति कारणेन अनुनासिकानां शब्दानाम् उच्चारणे अहम् असमर्था अस्मि इति कृत्वा अनुनासिकरहितानाम् अक्षराणां पदानां प्रयोगं कृतवती। अनुनासिका एव प्रयुक्तं, नासिका नास्ति। नटेन एव उक्तं। पुनः स चिन्तितवान्, तादृशं काव्यं कुत्र अस्ति, तादृशश्लोकः कुत्र अस्ति यत्र अनुनासिकः एकः अपि वर्णः नास्ति। सोपृच्छतु कविं गत्वा, भवान् कृपया तादृशं पद्यं गद्यं वा लिखतु, प्रयोक्तुम् इच्छामि। तस्य नाट्याचार्यस्य प्रार्थनां मानयित्वा कविना एकः प्रबन्धः निरनुनासिकप्रबन्धः। निरनुनासिकप्रबन्धः तत्र शूर्पणखावचने अनुनासिकानाम् अक्षराणां प्रयोगः अस्ति। कथं कर्तुं शक्यते? तादृशः श्लोकः। तत्र भुजपराक्रमस्य कार्यं वक्तव्यम् आसीत्। रावणस्य भुजपराक्रमम् अधीतम्। किं वदामः? दिक् ते भुजान्, ते भुजान् दिक् इति। तर्हि भुजानि नकारः आगच्छति। अनुनासिकस्य प्रयोगः न कर्तुं शक्यते। कथं तर्हि भुजान् इति वक्तुं शक्यते? तस्मात् कविना लिखितं दिक् ते भुजा, ते भुजाः इति। भुजा भुजे भुजाः, भुजां भुजे भुजाः। द्वितीया बहुवचने स्त्रीलिंगे भुजाः इति। कविः लिखितुं शक्यते, नटस्तु क्लेशान्तरं प्रविष्टः। कथमेतत्? तेन रङ्गमध्ये उक्तं रावणस्य भुजाः यद्यपि पराक्रमोपेताः, परन्तु अहं न तथा मन्ये। एते भुजाः इति वक्तुं न योग्याः। पुल्लिङ्गशब्देन निर्देष्टुं न योग्याः। अतः स्त्रीलिङ्गेन एव। एते दुर्बलाः सन्ति, अबलाः सन्ति,
तस्मात् भुजा एव तथा प्रयोगे एव युक्ता न भुजान्ति तदा कवि उक्तवान् मयापि एवं चिन्तितमासीत् व्याख्याता वेत्ति न कवि कविमपि अतिलेख्य गच्छति व्याख्याता एवं नटानां कृते रचनानुसारेण रङ्गावतरणम् एतद्द्वयम् अपि प्रवृत्तम् आसीत् भगवतो नरसिंहस्य कथा रङ्गे न प्रयुज्यते नास्ति तथाविधानि काव्यानि भगवतः कथां श्रोतुम् इच्छा अस्मि तस्मात् अहं प्रह्लादचरितं नाम काव्यं लिखामि इति कृत्वा कविना प्रह्लादचरितमिति काव्यं लिखितं स च कविः न केवलं कविः पण्डितवरेण्यः द्वेधा पण्डितराजा च केरलराज्ये कोच्चिराज्या अधिपः आसीत् महाराजा आसीत् रामवर्मा परीक्षित् इति महाराजा परीक्षित अपराजेन महाराजेन रामवर्मणा तत् लिखितं महापण्डितः आसीत् महाकविश्च आसीत् तत्र भवता प्रह्लादचरितं नाम काव्यं लिखितं तत्र प्रह्लादस्य नरसिंहस्य च कथा विस्तरेण वर्णिता सर्वं लिखितं तदनन्तरं मनसि इच्छा अभवत् केवलं काव्यरूपेण अस्य पठनमात्रमेव न आवश्यकं रङ्गे प्रयोक्तव्यः किं कुर्मः सः तस्य राजधानी समीपे मन्दिरमस्ति तत्र प्रतिवर्षम् उत्सवावसरेषु चाक्यार्कूत्तु कलाविशेषस्य प्रयोगः तत्र ये कलाकाराः कलाकोविदाः आगच्छन्ति तान् प्रत्यापृच्छति कृपया अस्य प्रयोगं कुर्वन्तु ते पठितवन्तः अनन्तरम् उक्तवन्तः यदस्माभिः पूर्वं गुरुमुखात् अधीतमस्ति तस्यैव प्रयोगः कर्तुं शक्यते नूतनस्य काव्यस्य अध्ययनं रङ्गोचितया रीत्या तस्य प्रयोगं च कर्तुं वयं न सिद्धाः समर्थाः महाराजस्य मनसि चिन्ता किं कर्तुं कतिपयदिवसानन्तरं तत्र भवतां शिष्यः अस्माकं मातामहः अस्माकं विद्यागुरुश्च यस्य स्मरणं पूर्वं कृतं नाट्याचार्य आदि बहुविदितभाजा माणिमाधवचाक्यार् महाशयानां तत्र मन्दिरे गमनम् आवश्यकं जातमासीत् देवालये तदा महाराजस्य भृत्याः आगत्य अपृच्छन् माधवम् आह्वयन्तु भवन्तः द्रष्टुमिच्छामि विनीतः असौ महाभागः तत्र गतः तत्र अपरमपि कारणमस्ति मम मातामहः अस्यैव महाराजस्य साक्षात् शिष्यः यदा महाराजस्थानाधिरूढाः अभवन् ततः प्राक् कतिपयवर्षेभ्यः पूर्वं तस्य यौवनकाले मम मातामहः तेषां शिष्यः आसीत् न्यायशास्त्रम् अलङ्कारशास्त्रं नाट्यशास्त्रं च तस्मात् अधीतवान् तत्र भवता मुक्तावली दिनकरी प्रभृतीनां ग्रन्थानां
പഠനാനന്തരം തദുപരി സുബോധിനി इति ग्रन्थः विरचितः आसीत्। महापण्डितः तत्र भवन्तः बहुशास्त्रपण्डितः पुनः महाराजसम्मतः। तेन महाराजेन उक्तं मया एकं चम्पूकाव्यं विलिखितमस्ति, तद् रङ्गे प्रयोक्तं द्रष्टुम् शक्यते। विनीतेन शिष्येण उक्तं श्रमं करिष्यामि, यदि गुरुणा कृपा अस्ति सर्वं शुभं भविष्यति इति मन्ये। एवं तेन तस्य प्रबन्धस्य एकः भागः तस्मिन्नेव दिने कण्ठस्थीकृतः। तस्मिन्नेव दिने रात्रौ निद्रां परित्यज्य पठित्वा एकः भागः कण्ठस्थीकृतः। तदेव अन्यस्मिन् दिने रङ्गे प्रयुक्तः। पुनः कतिपयवर्षानन्तरं पूर्णं प्रबन्धं रङ्गे प्रयुक्तवान्। महाराजः गुरवः अत्यन्तं सन्तुष्टाः। एवं नूतनतया अपि कवयः प्रबन्धरचनं रङ्गे प्रयुक्तं द्रष्टुं वाञ्छन्ति च। तस्मात् तादृशानां चम्पूप्रबन्धानां रचना तत्र केरळे एतादृशानां लघूनां चम्पूकाव्यानां प्रबन्धसंज्ञा प्रदत्ता अस्ति। भागवतं चम्पू अस्ति, रामायणचम्पू अस्ति, भारतचम्पू अस्ति। तादृशानां बृहदाकाराणां मध्ये एतेषां प्रबन्धसंज्ञया गणना भवति। लघूनां चम्पूकाव्यानां प्रबन्धसंज्ञा, अन्येषां सामान्यरीत्या चम्पूकाव्यम् इति संज्ञा अस्ति। अन्येषामपि कदाचित् प्रबन्धसंज्ञा प्रयुज्यते, गद्यप्रबन्ध इति पद्यप्रबन्ध इति सामान्यः। चम्पूप्रबन्धः इति केरळेषु एतादृशकाव्यानां निर्देशार्थं प्रयुज्यमानम् अस्ति। एवं काव्यप्रयोगे सरसतापादनार्थं व्याख्यानावसरे विशेषाः विषयाः संयुज्यन्ते। कदाचित् दीर्घदीर्घाणां गद्यानाम् उच्चारणं, श्लोकानाम् उच्चारणं, संभाषणात्मकानां भागानां अवतरणम्, उक्तिप्रत्युक्तिरूपेण उच्चारणं। रीतिः विभिन्ना, संभाषणात्मकः भागः अस्ति। उदाहरणार्थम् अर्जुनः तीर्थयात्रामध्ये वर्तते। कथा ज्ञायते। तीर्थयात्रानिरतः सः तत्र गत्वा द्वारकां तस्य मनसि श्रीकृष्णभगिनीं सुभद्रां प्रति अनुरागः दृढः अस्ति। सः तु तत्र तीर्थयात्रानिरतः वेषप्रच्छन्नः सन्यासी वेषधारी। वेषस्तादृशः भगवतश्चिन्ता क्रियते इति उच्यते, परन्तु हृदि चिन्ता सुभद्राबद्धा। राजधान्यां या रीतिः अस्ति तदनुसारेण यतिवर्यस्य तस्य सादरं तत्र स्वागतम् अस्ति। तस्य शुश्रूषार्थं एषा सुभद्रा एव नियुक्ता भवति। सखीभिः सह सुभद्रा तस्य शुश्रूषणं करोति। कतिपयदिवसानन्तरं
सुभद्राया मनसि शङ्का एषः कः न सन्न्यासी न तीर्थचारी वा तस्य दृष्टिरन्या उक्तिरन्या तस्मात् सुभद्रा एकस्मिन् अवसरे एकान्ते तम् एवं पृच्छति किं पृच्छति इन्द्रप्रस्थं किमसि गतवान् तत्र सम्बन्धिनी न कुन्दीदेवी किं कुशलिनी धर्मजी नन्देर्धर्मजन्ती पुत्रस्तस्याः स खलु विजयः क्लिश्यते तीर्थचारैः तीर्थस्नायुं किमु स भवता वीक्षितो वा श्रुतो वा ज्ञातं सामान्यं सुभद्रा भवान् तीर्थयात्रां निरतः खलु तत्र गच्छति खलु बहूनि तीर्थानि दृष्टानि स्नानमपि तन्मध्ये इन्द्रप्रस्थं कृतवान् वा इन्द्रप्रस्थं किमसि गतवान् गतं सगौरवम् उत्तरं दत्तं यदि वेद्येव गतं तत्र सम्बन्धिनी न कुन्दीदेवी किं कुशलिनी तत्र अस्माकं मम कुटुम्बस्य सम्बन्धिनी राज्ञी कुन्दीदेवी अस्ति सा किं कुशलिनी तस्याः कुशलं खलु सा सुखी वर्तते सुष्ठु वर्तते किल तथा पुनः प्रश्नः नन्दनैः धर्मजाद्यैः धर्मपुत्रप्रभृतिभिः पुत्रैः सह सा माता कुशलिनी खलु तस्याः कुशलं खलु पुत्राणामपि कुशलं खलु सर्वेषां तेषां कुशलम् इति निर्विकार इव उत्तरं वदति यतिवेद्यः अस्ति तस्मात् एतत्सर्वं तदा सुभद्रा मया एवं श्रुतं धर्मजातीनां पुत्राणां मध्ये कश्चन इदानीं तीर्थचारी बहुषु तीर्थेषु गच्छन् पर्यटनं नास्ति पुत्रस्तस्याः स खलु विजयः क्लिश्यते तीर्थचारैः क्लिश्यते इति श्रुतम् एवमस्ति श्रुतं मया तर्हि अपरः सन्देहः अस्ति तीर्थस्नायुं यदि वेद्यः किं स भवता वीक्षितो वा श्रुतो वा सः अर्जुनः भवता श्रुतः वा दृष्टः एतदेव तस्य कदा तीर्थस्थानमस्ति तन्मध्ये इन्द्रप्रस्थं नामकं स्थानमस्ति तत्रापि बहवः गच्छन्ति तत्र कुन्दीदेवी अस्ति तस्य पञ्चपुत्राः सन्ति तेषां मध्ये प्रथमो भवति धर्मात्मजः सर्वम् उक्तम् अन्ते तेषु अन्यतमः अस्ति अर्जुनः स इदानीं तीर्थचारी भवति सः दृष्टः वा श्रुतः तर्हि किं वक्तुं शक्यते सर्वं जानाति भवान् इन्द्रप्रस्थं जानाति कुन्दीदेवीं जानाति धर्मात्मजं जानाति अर्जुनं जानाति स तीर्थचारी इति जानाति तर्हि इदानीम् उत्तरमस्ति उत्तरं वक्तव्यमेव खलु क्लेशः
तथापि समर्थः सः यतिवर्यः अथवा यतिवर्यरूपधारी अर्जुनः सम्भाषणमाध्यमेन उत्तरं ददाति। आर्या तथा कुशलिनी खलु। आर्या अभिवन्द्य सा कुन्तीदेवी कुशलिनी एव, तस्याः कुशलम्। धर्मजात्यास्तत्सूरवश्च, यथा भवत्या पृष्टं तदा वदामि, धर्मात्मजातयः तस्याः पुत्राः अपि कुशलिनः एव। विजयस्तुदानीं यमधिगत्य भवति विशेषेण पृष्टवती स पुनः विजयः इदानीं क्लिश्य केन तीर्थचार्य कथं सन्न्यासमेत्य सन्न्यासं स्वीकृत्य सः सन्यासी च। अतः तमधिगत्य अधिकं न पृच्छतु। यं कार्यमुद्दिश्य भवती पृच्छति तादृशेषु विषयेषु तस्य तात्पर्यं नास्ति, तत्परः नास्ति। सः इदानीं सन्यासी अस्ति। कथं कीदृशं सन्यासं? सन्यासमेत्य कपटात् सन्यासं। तद् साक्षात् सन्यासं। सन्यासी वेषं कृत्वा, सन्यासी इति भावः नाट्यं, तादृशं वेषम् अवलम्ब्य वर्तते। कुत्र वर्तते? इह अस्मिन् राज्ये। कथम् इह वृष्णिपुर्यामास्ते। अस्मिन्नेव वृष्णिपुर्यां द्वारकाराजधान्याम् आस्ते। आस्ते इति वर्तमानकाले, आसीदिति न, आगमिष्यति इति न, आगच्छन् अस्ति इति वा न। आस्ते अत्रैव। कथं? केनापि न दृष्टः न श्रुतः। कथम् अत्र वर्तते? तीर्थचारी वर्तते साधु। तीर्थेषु सन्यासिनां तीर्थाटकानां कार्याणि सन्ति। इह किमस्ति तस्य अस्मिन् राज्ये राजधानी मध्ये? उत्तरं ददाति अर्जुनः, आस्ते मुकुन्दसहज्या परिरम्भकाङ्क्षी। ईश्वर साक्षात्कारकाङ्क्षी न एष सन्यासी। किं काङ्क्षति? किं वाञ्छति? मुकुन्दसहज्या परिरम्भम् एव काङ्क्षति। आर्या तथा कुशलिनी खलु। धर्मजात्यास्तत्सूरवश्च नितरां विजयस्तुदानीं सन्यासमेत्य कपटात् इह वृष्णिपुर्यामास्ते। मुकुन्दसहजा परिरम्भकाङ्क्षी इति एवं सम्भाषणरूपेण कार्यावतरणं। सर्वं सम्भाषणात्मकं वर्तते। सुभद्रा पृच्छति, अर्जुनः उत्तरं ददाति। तस्याः मनसि किम् अस्ति इति अर्जुनः जानाति। तस्य गोपनं कृत्वा अर्जुनः उत्तरं ददाति। अर्जुनः यस्य गोपनं करोति तत् सुभद्रा जानाति। एवं सदस्याः अपि अन्ततो गत्वा सर्वं जानन्ति। तादृशी रीतिः अस्ति। सरलया रीत्या एतत् सर्वं क्रियते। अपरत्र परिहासरूपेण एतादृशानां कार्याणि कथमेतत्? महाराजः दुर्योधनः आत्मनः सदसि श्रीकृष्णः पाण्डवानां दूतरूपेण आगच्छति इति ज्ञात्वा
सदस्यान् वदति तत्र बहवः